जानकी वल्लभो रामो जानकी वल्लभो रामो विरामो विघ्ननाशन विरामो विघ्ननाशन सहस्रांशुर्महाभानुर् वीरबाहुर्महोदधी वीरबाहुर्महोदधी समुद्रोपधीरकूपार समुद्रोपधीरकूपार पारावारः सरित्पति पारावार सरित्पति गोकुलानन्दकारी च गोकुलानन्दकारी च प्रतिज्ञापरिपालकः प्रतिज्ञा परिपालकः सदा रामः सकृपा रामो सदा राम कृपा रामो महारामो धनुर्धरः महारामो धनुर्धरः पर्वतः पर्वताकारो पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः गयो गेयो द्विजप्रियः कम्बलाश्वतरो रामो कम्बलाश्वतरो रामो रामायण प्रवर्तकः रामायण प्रवर्तकः द्यौर्दिवो दिवसो दिव्यो द्यौर्दिवो दिवसो दिव्यो भव्यो भावी भयापः भाव्यो भावी भयापः पार्वती भाग्यसहितो पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान् भ्राता लक्ष्मी विलासवान् विलासी साहसी सर्वी विलासी साहसी सर्वी गर्वी गर्वितलोचना गर्वी गर्वितलोचना मुरारिर्लोकधर्मज्ञो मुरारिर्लोकधर्मज्ञो जीवनो जीवनान्तकः जीवनो जीवनान्तकः यमो यमादिर्यमनो यमो यमवीर्यमनो यामि यामविधायकः यामि यामविधायकः बंशूली पांशुली पांशु बंशूली पांशुली पांशु पाण्डुरर्जुनवल्लभ पाण्डुरर्जुन वल्लभ ललिता चन्द्रिका माली ललिता चन्द्रिका माली माली मालाम्बुजाश्रयः माली मालाम्बुजाश्रयः अम्बुजाक्ष्यो महायक्ष्यो अम्बुजाक्षो महायक्षो दक्षश्चिन्तामणि प्रभो दक्ष चिन्तामणि प्रभो मणिर्दीनमणिश्चैव मणिर्दीनमणिश्चैव केदारो बदराश्रयः केदारो बदराश्रयः बदरी वनसम्प्रीतो बदरी वनसम्प्रीतो व्यासः सत्यवती सुतः व्यास सत्यवती सुतः अमरारी निहन्ता च अमरारी निहन्ता च सुधा सिन्धुर्विधुदयः सुधा सिन्धुर्विधुदयः चन्द्रो रविः शिवः शूली चन्द्रो रविः शिलाशूली चक्री चैव गदाधरः चक्री चैव गदाधरः श्रीकर्ता श्रीपतिः श्रीदः श्रीकर्ता श्रीपति श्रीधः श्रीदेवो देवकी सुतः श्रीदेवो देवकी सुतः
श्रीपतिः पुण्डरीकाक्ष श्रीपति पुण्डरीकाक्ष पद्मनाभो जगत्पतिः पद्मनाभो जगत्पतिः वासुदेवो प्रमेयात्मा वासुदेवो प्रमेयात्मा केशवो गरुडध्वजः केशवो गरुडध्वजः नारायणः परं धाम नारायणः परं धाम देवदेवो महेश्वरः देवदेवो महेश्वरः चक्रपाणिकलापूर्णो चक्रपाणिकलापूर्णो वेदवेद्यो दयानिधि वेदवेद्यो दयानिधिः भगवान् सर्वभूतेषु भगवान् सर्वभूतेषु गोपालः सर्वपालकः गोपालः सर्वपालकः अनन्तो निर्गुणोऽनन्तो अनन्तो निर्गुणोऽनन्तो निर्विकल्पो निरञ्जनः निर्विकल्पो निरञ्जनः निराधारो निराकारो निराधारो निराकारो निराभासो निराश्रयः निराभासो निराश्रयः पुरुषः प्रणवातीतो पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः मुकुन्दः परमेश्वरः क्षणावनिः सार्वभौमो छडावनि सार्वभौमो वैकुण्ठो भक्तवत्सलः वैकुण्ठो भक्तवत्सलः विष्णुर्दामोदरः कृष्णो विष्णुर्दामोदरः कृष्णो माधवो मथुरापति माधवो मथुरापति देवकी गर्वसम्भूतो देवकी गर्वसम्भूतो यशोदा वत्सलो हरिः यशोदा वत्सलो हरे शिवः सङ्कर्षणः शम्भुर् शिवा शङ्कर षडा शम्भुर् भूतनाथो दिवसपतिः भूतनाथो दिवसपतिः अव्यय सर्वधर्मज्ञो अव्यय सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्मलो निरुपद्रवः निर्वाणनायको नित्यो निर्वाणनायको नित्यो नीलजीमूतसन्निभः नीलजीमूतसन्निभः कलाक्षयश्च सर्वज्ञः कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः कमलारूप तत्परः ऋषिकेशः पीतवासो ऋषिकेशः पीतवासो वसुदेव प्रियात्मजः वसुदेव प्रियात्मजः नन्दगोपकुमारार्यो नन्दगोपकुमारार्यो नवनीतासनः प्रभु नवनीतासन प्रभो पुराणपुरुषः श्रेष्ठ पुराणपुरुषः श्रेष्ठः शङ्खपाणिसुविक्रमः शङ्खपाणिषु विक्रमः अनिरुद्धश्चक्ररथः अनिरुद्धश्चक्ररथः साङ्गः पाणिश्चतुर्भुजः साङ्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गदाधरसुरातिघ्नो गोविन्दो नन्दकायुधः गोविन्दो नन्दकायुधः वृन्दावनचरः सौरीर् वृन्दावनचरः सौरीर् वेणुवाद्यविशारदः वेणुवाद्यविशारदः तृणावर्तान्तको भीमो तृणावर्तान्तको
भीमो साहसो बहुविक्रमः साहसो बहुविक्रमः सकटासुरसंहारे सकटासुरसंहारे बकासुरविनाशनः बकासुरविनाशनः धेनुकासुरसंघातः धेनुकासुरसंघातः पूतनारिर्नृकेसरी पूतनारिर्नृकेसरी पितामहो गुरुः साक्षी पितामहो गुरु साक्षी प्रत्यगात्मा सदा शिवः प्रत्यगात्मा सदा शिवः अप्रमेयः प्रभु प्राज्ञो अप्रमेय प्रभु प्राज्ञो प्रतर्क्यः स्वप्नवर्धनः प्रतर्क्य स्वप्नवर्धनः धन्यो मान्यो भवो भावो धन्यो मान्यो भवो भावो धीरशान्तो जगद्गुरुः धीरा शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो अन्तर्यामीश्वरो दिव्यो दैवज्ञो देवता गुरुः दैवज्ञो देवता गुरु क्षीराब्धिशयनो धाता क्षीराब्धि शयनो धाता लक्ष्मीवान् लक्ष्मणाग्रजः लक्ष्मीवाल्लक्ष्मणाग्रजः धात्रीपतिरमेयात्मा धात्रीपतिरमेयात्मा चन्द्रशेखरपूजितः चन्द्रशेखरपूजिता लोकसाक्षी जगच्चक्षु लोकसाक्षी जगच्चक्षु पुण्यचारित्रकीर्तनः पुण्यचारित्रकीर्तनः कोटिमन्मथ सौन्दर्यो कोटिमन्मथ सौन्दर्यो जगन्मोहन विग्रह जगन्मोहन विग्रह मन्दस्मिततमो गोपो मन्दस्मिततमो गोपो गोपिका परिवेष्टितः गोपिका परिवेष्टितः फुल्लारविन्दनयनस् फुल्लारविन्दानयनस् चाणूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदन इन्दीवरदलश्यामो इन्दीवरदलश्यामो बर्हि बर्हावतंसकः बर्हे बर्हावतंसकः मुरलीनीनदाह्लादो मुरलीनीनदाह्लादो दिव्यमाल्याम्बराश्रयः दिव्यमाल्याम्बराश्रयः सुकपोलयुगशुभ्रू सुकपोलायुगसभ्रु युगलः सुललाटक युगलः सुललाटकः कम्बुग्रीवो विशालाक्ष्यो कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहुस् पीनवक्षश्चतुर्बाहुः चतुर्मूर्तिस्त्रिविक्रमः चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धो कलङ्करहितः शुद्धो दुष्टशत्रुनिबर्हणः दुष्टशत्रुनिबर्हणः किरीटकुण्डलधर किरीटकुण्डलधर कटकाङ्गदमण्डितः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः कटिसूत्रविराजितः मञ्जिररञ्जितपदः मञ्जिररञ्जितपदः सर्वाभरणभूषितः सर्वाभरणभूषितः विन्यस्तपादयुगलो विन्यस्तपादयुगलो
दिव्यमङ्गलविग्रह दिव्यमङ्गलविग्रह गोपिकानयनानन्द गोपिकानयनानन्द पूर्णचन्द्रनिवाहननः पूर्णचन्द्रनिवाहननः समस्तजगदानन्द समस्तजगदानन्द सुन्दरो लोकनन्दनः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी यमुनातीरसञ्चारी राधामन्मथवैभवः राधामन्मथवैभव गोपनारी प्रियो दान्तो गोपनारी प्रियो दान्तो गोपीवस्त्रापहारक गोपीवस्त्रापहारकः शृङ्गारमूर्तिश्रीधामा शृङ्गारमूर्तिश्रीधाम तारकोमूलकारणम् तारकोमूलकारणम् सृष्टिसंरक्षणोपाय सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जनः क्रूरासुरविभञ्जनः नरकासुरहारी च नरकासुरहारी च मुरारिर्वैरिमर्दनः मुरारिर्वैरिमर्दनः आदितेयप्रियो दैत्य आदितेय प्रियो दैत्य भीकरश्चेन्दुशेखरः भीकरस्सिन्धुशेखरः जरासन्धकुलध्वंसी जरासन्धकुलध्वंसी कंसारातिसुविक्रमः कंसारातिसुविक्रमः पुण्यश्लोकः कीर्तनीयो पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्य रुक्मिणी रमणा सत्य भामा जाम्बवती प्रियः भामा जाम्बवती प्रियः मित्रबिन्दानाग्नजीति मित्रबिन्दानाग्नजीति लक्ष्मणा समुपासितः लक्ष्मणा समुपासितः सुधाकरकुले जातो सुधाकरकुले जातो नन्तप्रबलविक्रमः नन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो भद्रासूर्यसुतानाथो लीलामानुषविग्रह लीलामानुषविग्रह सहस्रषोडशस्त्रीषु सहस्रषोडशस्त्रीषु भोगमोक्षैकदायक भोगमोक्षैकदायकः वेदान्तवेद्यसंवेद्यो वेदान्तवेद्यसंवेद्यो वैद्यो ब्रह्माण्डनायकः वैद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथ गोवर्धनधरो नाथ सर्वजीवदयापरः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वज्ञ सर्वसुलभः सर्वशास्त्रविशारदः सर्वशास्त्रविशारदः षड्गुणैश्वर्यसम्पन्ना षड्गुणैश्वर्यसम्पन्ना पूर्णकामो धुरन्धरः पूर्णकामो धुरन्धरः महानुभावः कैवल्य महानुभाव कैवल्य दायको लोकनायकः दायको लोकनायकः आदिमध्यान्तरहितः आदिमध्यान्तरहितः
शुद्ध सात्विक विग्रह शुद्ध सात्विक विग्रह असमानः समस्तात्मा असमान समस्तात्मा शरणागतवत्सलः शरणागत वत्सलः उत्पत्तिस्थिति संहार उत्पत्ति स्थिति संहार कारणं सर्वकारणं कारणं सर्वकारणं गम्भीरः सर्वभावज्ञ गंभीरः सर्वभावज्ञ सच्चिदानंद विग्रह सच्चिदानंद विग्रह विश्वक्सेन सत्यसंध विश्वक्सेन सत्यसंध सत्यवान् सत्यविक्रमः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः सर्वधर्मपरायणः आपन्नार्ति प्रसमानो आपन्नार्तिर्पसमानो द्रौपदी मानरक्षकः द्रौपदी मानरक्षकः कन्दर्पजनकः प्राज्ञो कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभव जगन्नाटकवैभवः भक्तिवश्यो गुणातीत भक्तिवस्यो गुणातीता सर्वैश्वर्यप्रदायकः सर्वैश्वर्यप्रदायकः दमघोषसुतद्वेषी दमघोषसुतद्वेषी बाणबाहुविखण्डनः बाणाबाहो विखण्डनः भीष्म भक्तिप्रदो दिव्य भीष्म भक्तिप्रदो दिव्य कौरवान्वयनाशनः कौरवान्वयनाशनः कौन्तेय प्रियबन्धुश्च कौन्तेय प्रियबन्धुश्च पार्थस्यन्दनसारथि पार्थस्यन्दनसारथिः नारसिंहो महावीर नारसिंहो महावीरः तम्भजातो महाबलः तम्भजातो महाबलः प्रह्लादवरदः सत्यो प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावरजो उपेन्द्र इन्द्रावरजो वामनो बलिबन्धन वामनो बलिबन्धन गजेन्द्र वरदः स्वामी गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो शेषपर्यङ्कशयनो वैनतेयरथो जयी वैनतेयरथो जये अव्याहत बलैशौर्य अव्याहत बलैश्वर्य सम्पन्न पूर्णमानसः सम्पन्न पूर्णमानसः योगेश्वरेश्वरः साक्षी योगेश्वरेश्वरः साक्षी क्षत्रज्ञो ज्ञानदायकः क्षेत्रज्ञो ज्ञानदायकः योगीरित्पङ्कजावासो योगिरित्पङ्कजावासो योगमाया समन्वितः योगमाया समन्वितः नादबिन्दुकलातीतस् नादबिन्दुकलातीतः चतुर्वर्गफलप्रदः चतुर्वर्गफलप्रदः सुषुम्णा मार्गसञ्चारी सुषुम्णा मार्गसञ्चारे देहस्यान्तरसंस्थितः देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण देहेन्द्रियमनः प्राण साक्षी चेतवः प्रसादकः साक्षी चेता प्रसादकः सूक्ष्म सर्वगतो देहि सूक्ष्म सर्वगतो देहि ज्ञानदर्पणगोचरः ज्ञानदर्पणगोचरः
तत्त्वत्रयात्मको व्यक्त तत्त्वत्रयात्मको व्यक्ता कुण्डली समुपाश्रितः कुण्डले समुपाश्रितः ब्रह्मण्य सर्वधर्मज्ञ ब्रह्मण्य सर्वधर्मज्ञ शान्तो दान्तो गतक्लमः शान्तो दान्तो गतक्लमः श्रीनिवास सदानन्दो श्रीनिवास सदानन्दो विश्वमूर्तिर्महाप्रभो विश्वमूर्तिर्महाप्रभो सहस्रशीर्षा पुरुषः सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात् सहस्राक्ष सहस्रपात् समस्तभुवनाधार समस्त भुवनाधार समस्त प्राणरक्षकः समस्त प्राणरक्षकः समस्त सर्वभावज्ञो समस्त सर्वभावज्ञो गोपिका प्राणवल्लभ गोपिका प्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः नित्यश्रीर्नित्यमङ्गलः व्यूहार्चितो जगन्नाथ व्यूहार्चितो जगन्नाथ श्रीवैकुण्ठपुराधिपः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो पूर्णानन्दघनीभूतो गोपवेशधरो हरि गोपवेशधनो हरिः कलापकुसुमश्यामा कलापकुसुमश्यामः कोमलशान्तविग्रह कोमलशान्तविग्रह गोपाङ्गनावृतो नन्तो गोपाङ्गनावृतो नन्तो वृन्दावनसमाश्रयः वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो वेणुवादरतः श्रेष्ठो देवानां हितकारकः देवानां हितकारकः बालक्रीडा समासक्तो बालक्रीडा समासक्तो नवनीतस्य तस्करः नवनीतस्य तस्करः गोपालकामिनी जारस् गोपालकामिनी जारस् चोरजारशिखामणि चोरजारशिखामणि परम ज्योतिः पराकाश परं ज्योति पराकाशः परावास परिस्फुटः परावास परिस्फुटः अष्टादशाक्षरो मन्त्रो अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः व्यापको लोकपावनः सप्तकोटिमहामन्त्र सप्तकोटि महामन्त्र शेखरो देवशेखरः शेखरो देवशेखरः विज्ञानज्ञानसन्धानस् विज्ञान ज्ञानसन्धानस् तेजोराशिर्जगत्पतिः तेजो राशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तलोक प्रसन्नात्मा भक्तमन्दारविग्रह भक्त मन्दार विग्रह भक्तदारिद्र्यदमनो भक्त दारिद्र्य दमनो भक्तानां प्रीतिदायकः भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्तलोक शिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताभीष्टप्रदा सर्व भक्ताघौघनिकृन्तनः भक्ता घौघनिकृन्तनः अपार करुणा सिन्धुर् अपार करुणा सिन्धुर् भगवान् भक्ततत्परः भगवान् भक्त तत्परः अपार करुणा सिन्धुर् अपार करुणा सिन्धुर् भगवान् भक्ततत्परः भगवान् भक्त तत्परः
इति श्रीसम्मोहनतन्त्रे इति श्रीसम्मोहनतन्त्रे पार्वतीश्वरसंवादे पार्वतीश्वरसंवादे श्रीगोपालसहस्रनामस्तोत्रम् श्रीगोपालसहस्रनामस्तोत्रम् सम्पूर्णम् सम्पूर्णम्